अनन्तसंसारसमुद्रतार नौकायितव्यं गुरुभक्तितव्यं वैराग्यसाम्राजः पूजनव्यं नमो नमः श्रीगुरुपादुकाभ्याम् कवित्ववाराशिनिशागराभ्याम् बुद्धमालिकाभ्याम् दूरीकृतानं रविपातितव्यं नमो नमः श्रीगुरुपादुकाभ्याम् यथाययो श्रीपतितां समीय कदाचिदभ्यसो नरीन्द्रवर्य मूकाश्च वाचास्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् नालीकनीकाशपदाहृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमाजनाभिषतति प्रदाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् हरिमौली व्रजरत्नकान्ति सरिद्विराज झषगञ्जकाव्यं नृपान्वदाम्यं नतलोकपन्तेः नमो नमः श्रीगुरुपादुकाभ्याम् आपान्धकारार्कपरं पराभ्यां तापत्रियहीन्द्रकगेश्वराभ्यां जाड्याग्निसंशोषणवादवाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् शमादिषट्कप्रणवैभवाभ्यां समाधिदानव्रतदीक्षिताभ्यां प्रमाधवाद्रिस्थिरभाविताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् स्पर्शापराणामखिलेष्टताभ्यां स्वाहा सहायाक्षधुरन्धराभ्यां स्वान्ता च भावा प्रजपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् कामादिसर्पव्रजगारुदाभ्यां विवेकवैराग्यनिधि प्रदाभ्यां बोधप्रदाभ्यां धृतमोक्षताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् अनन्तसंसारसमुद्रतार नौकायिकाभ्यां गुरुभक्तिकाभ्यां वैराग्यसाम्राजनपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् कवित्ववाराशिनिशागराभ्यां दौर्भाग्यदावाम्बुदमालिकाभ्यां दूरीकृतानं रविपातिताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् आययो श्रीपतितां समीयो कदाचिदप्याशु नरेन्द्रवर्य मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् कनीकशपदाकृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमाजनाभीष्टगति प्रदाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् आलिमौली व्रजरत्नकान्ति सरिद्विराज झषकन्यकाभ्यां
नृपद्वनाभ्यां नतलोकपन्तेः नमो नमः श्रीगुरुपादुकाभ्यां पापान्धकारार्कपरं पराभ्यां तापत्रयहीनखगेश्वराभ्यां दद्यात्तिसंशोषणवाडवाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां शमाधिषट्कप्रदवैभवाभ्यां समाधिदानव्रतदीक्षिताभ्यां रमानवाङ्घ्रि स्थिरभक्तिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां स्वार्चापराणामखिलेष्टताभ्यां स्वाहा सहायाक्षदुरन्धराभ्यां स्वान्ता च भावप्रदपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कामादिसर्पव्रजगारुडाभ्यां विवेकवैराग्यनिधि प्रदाभ्यां बोधप्रदाभ्यां मृतमोक्षताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् अनन्तसंसारसमुद्रतार नौकायिताभ्यां गुरुभक्तिताभ्यां वैराग्यसाम्राजः पूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कवित्ववाराक्षिनिशाकराभ्यां दुर्भाग्यदावां बुद्धमालिकाभ्यां दूरीकृताय रविपातिताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् अययो श्रीपतितां समीयो कदाचिदप्याशु धरेन्द्रवर्य मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नायीकनीकाशफलहृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमः नमो नमः श्रीगुरुपादुकाभ्यां आलिमूलीरजरत्नकान्ति सरिद्विराजशकन्यकाभ्यां विपन्वनाभ्यां नतलोकपन्तेः नमो नमः श्रीगुरुपादुकाभ्यां पापान्धकारार्कपरं पराभ्यां तापात्र्यहीन्द्रखगेश्वराभ्यां जद्याभिसंशोषणवाडवाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां शमादिषट्कप्रदवैभवाभ्यां समाधिदानव्रतदीक्षिताभ्यां रमाधवग्री स्थिरभक्तिकाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां स्वार्चापराणामखिलेष्टताभ्यां स्वाहा सहायाक्षदुरन्धराभ्यां स्वान्ता च भावप्रदपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कामादिसर्पव्रजगारुदाभ्यां विवेकवैराग्यनिधि प्रदाभ्यां बोधप्रदाभ्यां मृतमोक्षताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां
नमो नमः श्रीगुरुपादुकाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां